नमस्कारः। वार्तावल्याः नूतनेऽस्मिन् अंके भवतां सर्वेषां हार्दं स्वागतम्। अहमस्मि सत्यप्रिया। मया सह विद्यते मम सहयोगिनी सिद्धिदात्री। अभिवादनम्। रमणीयेऽस्मिन् ऋतुकाले वार्तावल्यामपि विषयाणां रमणीयत्वमादाय पुनरुपस्थिताः वयम्। सिद्धिदात्री, तर्हि किमस्ति अद्यतनस्य अङ्कस्य मनोहारित्वम्? अद्य तु गणित कला विज्ञानशास्त्रादि विषयान् अवलम्ब्य कार्यक्रमाः वैशिष्ट्यं भजन्ते। तत्र गणितविषयक संगोष्ठ्याः वृत्तं, चैतन्य महाप्रभु विषयकं विशिष्टं वृत्तं, सरल संस्कृत शिक्षणं, वी शान्ता रामाय आदराञ्जलिश्च अन्यतम वैशिष्ट्यानि। किम् आदौ सुभाषितं नास्ति? कथं नास्ति? सुभाषितेनैव माधुर्यमावहति वार्तावली। अस्य च भावसुरभिः निःशेषमपि कार्यक्रमं प्रभावयति। तर्हि ओजस्फूर्तिकरेण सुभाषितेनैव आरभामहे। बाल्यावस्था में यदि पढ़ाई लिखाई नहीं की, युवावस्था में पैसे नहीं कमाए, प्रौढ़ावस्था में पुण्य अर्जित नहीं किया, तो फिर वृद्धावस्था में कुछ नहीं कर पाओगे। If you don't study well in your childhood, don't earn well when young, don't perform good deeds in middle age, then you won't amount to anything in old age. सत्यं, यदि जीवनस्य प्रत्येकमपि पदक्रमे कार्यं नैवाचर्यते तर्हि चतुर्थे किं करिष्यति? आम्, ततः पूर्वमेव लौकिकं पारलौकिकं च ज्ञानम् अधिगन्तव्यम्। अथेदानीं वार्तावल्याः अग्रिमे पदक्रमे प्रस्तूयन्ते देशीयाः वैदेशिक्यश्च मुख्याः प्रवाहिवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना मलेशिया देशे व्यापारिक निवेश सम्मेलनं सम्बोधितं। मोदिना आसियान देशाः भारते निवेशार्थम् आहूताः। तेन निगदितं यत् भारते व्यापारः साम्प्रतं सरलीभूतः। प्रधानमन्त्री श्रीमोदी चीन प्रधानमन्त्रिणं ली कचियांगम् अथ च जापान प्रधानमन्त्रिणं शिंजो आबे इत्यमुम् अमिलत्। तमिलनाडोः कतिपयक्षेत्रेषु धारासारवृष्टिः, 20,100 जनाः मृताः। मुख्यमन्त्रीपदमारूढया जयललितया प्रत्येकं मृतकानां परिवाराय 4 लक्षरूप्यकाणां साहाय्यम् उद्घुष्टम्। केन्द्रेण च राज्याय सर्वसम्भव साहाय्यम् आश्वासितम्। बिहारे नीतीश कुमारेण पटना नगरस्थे गांधी मैदानाख्ये प्रांगणे पञ्चमवारं मुख्यमन्त्रित्वेन पदगोपनीयतायै प्रतिश्रुतम्। मुख्यमन्त्रिणा साकं 28 अन्ये मन्त्रिणोऽपि शपथम् अङ्गीकृतवन्तः। वेतनायोगेन केन्द्रप्रशासनस्य कर्मकराणां कृते प्रतिशतं 23.5 मिता वेतनावृद्धिः संस्तुता। न्यायमूर्तेः ए.के. माथुरस्य नेतृत्वयुतेन आयोगेन वित्तमन्त्रिणे अरुण जेटलिने एतद्विषयकं विवरणं समर्पितम्। विश्वहिन्दू परिषदः अन्ताराष्ट्रियोऽध्यक्षः अशोक सिंघलः गुणगांवस्थे मेदान्ता चिकित्सालये 17 दिनाङ्के पञ्चतां प्राप्तः। असौ दीर्घकालात् अस्वस्थः आसीत्। पाकिस्तानात् भारतं प्रत्यागतायाः मूकबधिर्युवत्याः गीतायाः DNA इति परीक्षणं महतो कुटुम्बेन सह साम्यं न धत्ते। विदेशमन्त्रालयेन परीक्षणपरिणामस्य पुष्टिं कुर्वता सूचितं यत् विषयेऽस्मिन् परिवाराय सूचना प्रदत्तास्ति। उत्तराखण्डे हिमालयस्योत्तुङ्गसानौ स्थितस्य बद्रीनाथधाम्नः कपाटं शीतकालाय श्रद्धालुभ्यः पिहितम्। अनेन साकमेव एषमो वर्षस्य चतुर्धाम यात्रापि अवसिता। चौधरी चरणसिंह विश्वविद्यालयस्य संस्कृत विभागेन 1 सप्ताहात्मको व्यास समारोहः समायोजितः।
ध्यानास्पदम् इदमस्ति यत् अयं कार्यक्रमः विगत 23 वर्षेभ्यः अनारतम् आमान्यते। अवसरेऽस्मिन् संस्कृतवादविवादस्पर्धा, शोधसङ्गोष्ठी, संस्कृतं कविसमवायः, यौगिकक्रियादर्शनं चेति नैके कार्यक्रमाः समायोज्यन्त, येषु भूरिच्छात्रैः सोत्साहं भागो गृहीतः। पेरिसाक्रमणस्य प्रमुख षड्यन्त्रकारी अब्देल हमीद अबाउदः मारितः। फ्रांसस्य युद्धविमानैः सीरियादेशे IS आतङ्किनां मुख्यस्थले रक्का नगरे अतिशयं वैमानिकाक्रमणम् आचरितम्। गोवायां 46तमः भारतीय अन्ताराष्ट्रिय चलच्चित्रोत्सवः समारब्धः। महोत्सवेऽस्मिन् 89 देशानां 87 प्रचितचलच्चित्राणि प्रदर्शयिष्यन्ते। भारतीय पनोरमा इत्यस्मिन् देशस्य सर्वतः 41 उत्कृष्टचलच्चित्राणि प्रचितानि सन्ति। तस्यैदं वैशिष्ट्यं वर्तते यत् एषमः औद्घाटनिककार्यक्रमे विनोद मकरा द्वारा विनिर्दिष्टं प्रियमानसम् इति संस्कृतचलच्चित्रं प्रदर्शितम्। सिद्धिदात्री, अन्यापि एका प्रमुखा वार्ता चैतन्यमहाप्रभुविषये। नातिचिरमेव वृन्दावने तस्य आगमनस्य 50 समायोजिता। आम्, तदर्थञ्च राष्ट्रपतेः उपस्थितौ भव्यकार्यक्रमः एकः सम्पन्नः। तद्द्रष्टुं चलामो वयं वृन्दावनम्। विविधसंस्कृतीनाम् एकीकरणाय जनेषु परस्परं सौहार्दसंवर्धनार्थञ्च चैतन्यमहाप्रभोः 500तमीं जयन्तीम् उपलक्ष्य नवम्बर् मासस्य 18 दिनाङ्कात् आरभ्य वृन्दावने सप्ताहात्मकः समारोहः समारब्धः। समारोहस्य अस्य उद्घाटनावसरे राष्ट्रपतिः श्री प्रणव मुखर्जी प्रत्यपादयत् यत् भारतीयसभ्यतायां बहुविधमतावलम्बिनः वर्तन्ते, परम् एते समेऽपि मानवतायाः विशालसागरे तथैव समाहिताः भवन्ति यथा नद्यः समुद्रे। अत्रावसरे राष्ट्रपतिः श्री मुखर्जी समाजे परिवर्तनस्य प्रवर्तनार्थं चैतन्यमहाप्रभुना प्रवर्तितानां प्रेम, समानता, सद्भावादि सद्गुणानाम् अनुकरणाय जनानाम् आह्वानम् अकरोत्। तत्र हि औद्घाटनिक समारोहे उत्तरप्रदेशस्य राज्यपालं रामनाईकं, मुख्यमन्त्रिणम् अखिलेश यादवं च समेत्य नैके गणमान्याः उपस्थिताः अवर्तन्त। सत्यम्, अध्यात्मं तु भारतीयजीवने प्राणरसत्वेन अभिषिञ्चितमस्ति। न केवलम् अध्यात्मं, विज्ञानमपि पुराकालादेव भारतीयजीवनस्य अभिन्नाङ्गम्। वस्तुतः अध्यात्मविज्ञानयोः सामञ्जस्यमेव भारतीयसंस्कृतेः वैशिष्ट्यं, न तत्र कश्चिदपि अन्तर्द्वन्द्वः। आम्, अत एव जगद्गुरुपदे आसीनम् अस्मदीयं भारतं। गणितक्षेत्रेऽपि भारतीयश्रेष्ठत्वं सर्वमान्यं। शून्यस्य सिद्धान्तं विना किं गणितस्य परिकल्पनापि शक्या? न कथमपि। सनातनभारतीयज्ञाननिधौ गणितशास्त्रं महत्त्वपूर्णं स्थानम् आदधाति। गणितमेवावलम्ब्य अनतिचिरं मुम्बय्याम् एका संवादसङ्गोष्ठी सम्पन्ना। गणितशास्त्रस्य इतिहासविकासविषये तत्र गहनचर्चा सञ्जाता। अमुमेव कार्यक्रमम् अधिकृत्य अद्य तृज्याप्रभागान्तर्गतम् अस्मदीयवार्ताहरेण अश्विनीकुमारमिश्रेण सङ्कलितं घटनावृत्तमेकं प्रस्तूयते। प्रशस्तिर्यमस्ति देशस्य सुख्यातगणितज्ञस्य प्रोफेसर् राधाचरणगुप्तस्य। लब्धप्रतिष्ठस्य गणितज्ञस्य भास्कराचार्यस्य 90वीं जयन्तीम् आलक्ष्य मुम्बय्याः भारतीयप्रौद्योगिकीसंस्थानस्य गणितस्य इतिहासविकासविषये विगते काले सम्मेलनमेकम् आयोजितम्। भारतस्य ख्यातिमण्डितगणितज्ञानां, खगोलशास्त्रज्ञानां च योगदानप्रकीर्तनम् आसीत् अस्य प्रयोजनम्। इंडियन सोसाइटी फॉर हिस्ट्री ऑफ मैथमेटिक्स इति नाम्ना एका संस्था वर्तते। सा संस्था प्रतिवत्सरम् एवं विदेश बहुत्र भारते तत्र तत्र गत्वा अस्माकं भारतीयगणितस्य यत् प्रामुख्यं वर्तते, यत् प्रायः बहवः न जानीयुः, तस्य परिचयार्थं तत्र तत्र गत्वा एवम् आयोजनं करोति।
मुम्बय्याः भारतीय प्रौद्योगिकी संस्थानस्य मानविकी समाज विज्ञान विभागस्य अनुभागोऽस्ति संस्कृते विज्ञान प्रविध्यनुभागः। प्राचीन भारतीय रिक्थस्य परिपोषणाय मुख्यतश्च संस्कृते गणित प्रविद्योः प्राचीन अर्वाचीन शोध शिक्षण प्रचार प्रसारार्थं कृतश्रमोऽयम् अनुभागः अनन्यसाधारणः। समसामयिक गणित प्रविद्योः अध्ययनानुसन्धानेन सहैव तत्र संस्कृतभाषायाः प्राचीन गणित खगोलशास्त्रीय विषयेषु अनुसन्धानमपि प्रवर्त्यते। Well, in India for a long time mathematics and astronomy were developed by the same people. You know, Aryabhatta is he a mathematician or an astronomer? Well, his book was on astronomy, but it involved a lot of new mathematics. So you see, as late as 1790, 1800, that's 100 years after Isaac Newton, Indian methods were at least as good as European methods, in some cases better, although they had not heard of Newton's laws. They did not make use of Newton's laws. सम्मेलनेऽस्मिन् गणित खगोलशास्त्र सम्बद्धानि कतिपय शोधपत्राणि प्रस्तुतानि परिशीलितानि च। संस्कृतभाषायाः विपुलसाहित्यनिधिं संरक्षितुं धीमद्भ्यः विद्वद्भ्यश्च तं सम्यक् स्वरूपे उपपादयितुम् अमुना अनुभागेन विधीयमानानि शोधपरकार्याण्यपि अन्यतमसत्रे प्रदर्शितानि। प्रसङ्गेऽस्मिन् सङ्गणके संयुक्ताक्षरलेखनार्थम् उपयुक्ता देवनागरी लिपिबद्धा रमणीय इत्येषा अभिनवा वर्णमालापि प्रदर्शिता। Indian mathematicians came up with many ingenious mathematical discoveries, sometimes before the West, but in a slightly different format. They didn't use, say, geometry like the Greeks had done, the Euclid, but were instead excellent at numerical approximations and iterative procedures, which were incredibly useful in a variety of contexts. We know, for example, among ancient authors there is Pingala, there is perhaps, if you count computational mathematics, there's Kautilya, there are all the people who have written on astronomy, so this Vateshwara, there is Lala, there's Shripati, there's Sridhara, there's Nilakanta, Nityananda, there are all the authors in the Madhava school in Kerala. I mean, really, we would be here all the rest of the afternoon just naming Indian mathematicians who made brilliant contributions. मुम्बय्याः भारतीय प्रौद्योगिकी संस्थानस्य अयम् अनुभागः प्राचीन संस्कृत वाङ्मयम् अन्तर्जाले सुलभायितुमपि प्रयासरतम्। सम्मेलनेऽस्मिन् ऋग्वेद सम्बद्धा अन्वेषण पद्धतिरपि एका प्रदर्शिता। देवर्षि पदान्वेषणी इत्येनाम् अनुसन्धान पद्धतिम् अवलम्ब्य ऋग्वेदे कस्यचिदपि देव ऋषि पदस्य सर्वत्र विहित प्रयोगानां युगपद अन्वेषणं सम्भवति। गणितं तु दैनन्दिनजीवनेऽपि क्षणे क्षणेऽपि समाविष्टमस्ति। इदमेव कालगणनायाः मुख्यस्रोतः। एनां कालगणनाम् एव ख्यापयति अद्य अस्मदीया सरल संस्कृत शिक्षिका मंगला कवठेकरः। नमस्कार। सरल संस्कृत शिक्षण के इस अभिनव अंक में आप सभी का हार्दिक स्वागत है। जैसा कि आप सभी जानते हैं, दीपावली अभी कुछ ही दिन पहले बीत चुकी है और ये मौसम, ये महीना, ये काल, ये बड़ा ही आह्लाददायक, स्फूर्तिदायक, मनोरम सा है। वर्षा ऋतु बीत चुकी है और शीत ऋतु के आने की सुगबुगाहट है। तो इसी मनोरम काल को लेते हुए, इसी सूत्र का अवलंब करके आज हम अपने इस शिक्षण क्रम में बातें करेंगे काल से संबंधित, भारतीय कालगणना से संबंधित। तो आज का हमारा पहला वाक्य होगा, कालस्य गणनायाः पद्धतिः कालगणना उच्यते। कालस्य गणनायाः पद्धतिः कालगणना उच्यते। अर्थात काल को गिनने की पद्धति को कालगणना कहा जाता है। भारतीय कालगणना और आंग्ल कालगणना, ये दो प्रमुख कालगणना की पद्धतियां हैं। आंग्ल कालगणना तो आप जानते ही हैं, जनवरी से लेके दिसंबर तक यह आंग्ल कालगणना कही जाती है। लेकिन भारतीय कालगणना अंग्रेजी
कालगणना के हिसाब से देखी जाए तो मार्च या अप्रैल महीने से शुरू होती है और फरवरी या मार्च महीने तक समाप्त होती है। इसमें भी 12 महीने होते हैं। तो हमारा अगला वाक्य है भारतीय कालगणनायाम अपि 12 मासाः भवन्ति। भारतीय कालगणनायाम अपि 12 मासाः भवन्ति। भारतीय कालगणनायाम अपि 12 मासाः भवन्ति। भारतीय कालगणना में भी 12 मतलब 12 महीने होते हैं। और आजकल जो चल रहा है वह है कार्तिक मास। दिवाली की वजह से आप सब जानते ही हैं कार्तिक मास। कार्तिक मास भारतीय कालगणना का 8वां महीना है और हमारा संस्कृत वाक्य है भारतीय कालगणनायाम कार्तिक मासः अष्टमो मासः वर्तते। भारतीय कालगणनायां कार्तिक मासः अष्टमो मासः वर्तते। भारतीय कालगणना में कार्तिक का महीना 8वां महीना है। आप सभी इसका आनंद उठाइए। ये थे आज के वाक्य। इसी तरह से और कुछ नई जानकारी लेकर हम फिर से उपस्थित होंगे। आप सब कार्तिक मास का आनंद लीजिए और हमें अनुमति दीजिए। नमस्कार, शुभम भवतु। सत्यप्रिये मन्ये कालगणनापि नूनं विज्ञानाधिष्ठिता एव। पुनरत्रापि अध्यात्मविज्ञानयोः सामञ्जस्यमेव स्फुटीभवति। अध्यात्मप्रधाने अस्मदीय वेदनिधौ अपि विज्ञानमेव समाविष्टमस्ति। एनमेव विषयमवलम्ब्य वाराणस्यां पाणिनिकन्या महाविद्यालये आयोजनमेकं सम्पन्नम्। वेदेषु विज्ञानम् इत्यासीत् तत्र प्रमुखः चर्चाविषयः। पश्यामस्तावत्। वेदास्तावत् दर्शनशास्त्रेण सहैव विज्ञानस्यापि स्रोतांसि मन्यन्ते। अचिरमेव वाराणसीस्थे पाणिनि कन्या महाविद्यालये एकं राष्ट्रीय वैदिक सम्मेलनं विशेषतया आयोजितम्। कार्यक्रमेऽस्मिन् वेदेषु विज्ञानमधिकृत्य परिचर्चितम्। त्रिदिवसीये अस्मिन् आयोजने जम्मू, हिमाचल प्रदेश, महाराष्ट्र, बिहार, झारखण्ड समेतानां नेपालस्य चापि कतिपय विश्वविद्यालयानां विद्वांसः सहभागिनः आसन्। वेदेषु विज्ञानम् इति विषयम् अधिकृत्य इदं सम्मेलनं समायोज्यत। तत्र विभिन्नं विज्ञानं, वेदेषु नृविज्ञानं, सैन्यविज्ञानम् इत्यादि बहूनि विभिन्नप्रकरणं विषयम् अधिकृत्य विद्वांसः स्वीयां चर्चां चर्चितवन्तः। सर्वस्मिन् विश्वे यदपि ज्ञानं विज्ञानं प्रसृतम् अद्य दृश्यते, गणितविद्या, भूगोलविद्या, भूगर्भविद्या, खगोलविद्या, नक्षत्रविद्या, सर्वं विज्ञानं सर्वा विद्या वेदे एव विद्यते। सम्मेलनानुषङ्गेण नाना कार्यक्रमाः अपि प्रस्तुताः। प्रसङ्गेऽस्मिन् महिलाभिः मन्त्रोच्चारपूर्वकं हवनानुष्ठानं विहितं। शास्त्रीय गायन कार्यक्रमाश्चापि प्रस्तुताः। ताभिः आत्मरक्षायाः विविधाभ्यासान् प्रस्तूय लोकाः मुग्धताम् आपादिताः। अवधेयमिदं यद् वाराणसीस्थः पाणिनि कन्या महाविद्यालयः स्वतन्त्रमेकम् अभिज्ञानम् आधत्ते। तत्र हि महिलाः सविधि गुरुकुलपरम्परानुसारं वैदिक मंत्रोच्चार कर्मकाण्ड विषये प्रशिक्ष्यन्ते। सममेव रामायण महाभारताभ्यां साकं तत्र वेदचतुष्टयमपि कन्याभ्यः प्रशिक्ष्यते। कन्या महाविद्यालयस्य प्रस्तुतिरेषा यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इत्येनाम् उक्तिमेव सत्यापयति। तत्र गीत संगीतादिकलास्वपि स्त्रीवर्गस्य प्राधान्यं लक्षितम्। गीतसङ्गीतोल्लेखेन स्मरामि। किम्? शृणु।
वर्धापनानि सन्तु ते। अरे इदं तु अस्माकं स्पर्धागीतं दर्शकेभ्यः स्मारणीयम्। अजीब दास्तां है, कहाँ शुरू कहाँ खत्म, ये मंजिलें हैं कौन सी, न वो समझ सके न हम। अस्य गीतस्य गेयतानुकूल मौलिकानुवादः नवम्बर मासस्य 23 दिनं यावत् प्रेषणीयः। स्पर्धानिर्णयश्च ततोऽनन्तरम् 28 दिनाङ्के घोषयिष्यते। सिद्धिदात्री मा विस्मर, अस्माभिः स्पर्धानियमाः अपि घोषणीयाः। अवश्यं, तर्हि स्पर्धानियमाः सन्ति। स्पर्धायां विधेयः गीतानुवादः शास्त्रीयनियमानाम् अपेक्षया सर्वजनग्राही सरलशब्दान्वितो भवेत्। गीतानुवादे काव्यशास्त्रीयनियमानां याथातथ्यमनुपालनं नानिवार्यम्। स्पर्धायाः औपचारिकनिर्णयघोषणातः प्राक् गीतानुवादस्य सामाजिकसञ्चारमाध्यमैः प्रसारणम् आयत्याम् अपात्रताकरं सेत्स्यति। अधिगतस्पर्धागीतप्रविष्टिषु सर्वाधिकं साम्यं भजमाना अनुवादप्रविष्टिः शास्त्रव्याकरणदृशा सर्वाङ्गपरिपूर्णा न सत्यपि पुरस्कारार्थं चेष्यति। स्पर्धानिर्णायकमण्डलस्य निर्णयः सर्वमान्यः तर्कातीतश्च भविष्यति। गीतानुवाद प्रेषणार्थम् अस्मदीया सङ्केतावलिः अस्ति ddnewsforsanskrit@gmail.com। अनुवादेन सहैव स्पर्धकैः स्वीयनाम, दूरभाषक्रमाङ्कः, निवासक्षेत्रं चापि उल्लेखनीयम्। भवद्भिः स्वीयछायाचित्रमपि अवश्यमेव प्रेषणीयम्। सत्यप्रिये, नाहं विस्मर्तुं पारये तद्गीतं। सङ्गीतदृष्ट्या तु भारतीयचलच्चित्रोद्योगेन मन्ये सुवर्णकालः अनुभूतः। तस्मिन्नेव काले नैके दिग्गजकलाकाराः अविद्यन्त। तेषामेव पुण्यस्मरणार्थम् अद्य विशेषैका प्रस्तुतिः। नहि त्वं मां विस्मारयितुं क्षमसि इत्येषः उपप्रभागः चलच्चित्रजगतः तेभ्यः जनेभ्यः समर्पितः, यहि क्षेत्रे अस्मिन् विशिष्टकीर्तिपदम् अधिगतम्। दो आंखें 12 हाथ, छनक छनक पायलबाजी इत्यादि चलच्चित्राणि तु भवन्तां स्मृतिपटले मन्ये इदानीमपि अक्षयपदारूढानि। तर्हि प्रभागे अस्मिन् अद्य अस्माभिः स्मर्यते चलच्चित्रजगतः प्रायोगिकविधायाः प्रणेता, महान् चलच्चित्रकारः, अभिनेता च वी शान्तारामः। मालिक तेरे बंदे हम, ऐसे हो हमारे करम। चलच्चित्राङ्कनकलानाम् एकानुपमसङ्गमस्थली, या हि मूर्तिमती जीवनकलैव ख्यापयितुं शक्यते। हिंदी चलच्चित्रोद्योगस्य आविर्भावकाले प्रामुख्येन स्वपदम् आदधानेषु अन्यतमः आसीत् चलच्चित्रकारः वी शान्तारामः। विगतशताब्दीये प्रथमे संवत्सरे महाराष्ट्रे कोल्हापुरे अन्यतमजैनपरिवारे लब्धजन्मा शान्ताराम राजाराम वणकुद्रे बाबूराव पेण्टर सञ्चालिते महाराष्ट्रचलच्चित्रसमवाये कांश्चन क्षुद्रनियोगान् आचर्य स्वीयजीवनवृत्तिम् आरब्धवान्। चलच्चित्रक्षेत्रीयाणि सूक्ष्मातिसूक्ष्मतथ्यानि तेन लब्धप्रतिष्ठचलच्चित्रकारात् बाबूराव पेण्टर इत्यस्मात् अधीतानि। कतिपयवर्षेष्वेव चलच्चित्रनिर्माणकलां साङ्गोपाङ्गम् अभ्यस्य वी शान्तारामेण चलच्चित्रनिर्देशनधुरा निर्व्यूढा। निर्देशकरूपेण तदीयम् आद्यं चलच्चित्रम् आसीत् नेताजी पालकर इत्येतत्। डॉक्टर कोटनिस की अमर कहानी, दुनिया नामानि चेति समेषु तत्कालीन बहुचर्चितचलच्चित्रेषु शान्तारामेण चलच्चित्रनिर्मिति सम्बद्धाः विविधाभिनवसङ्कल्पनाः प्रयुक्ताः। छनक झनक पायल बाजे, दो आंखें 12 हाथ च इत्येतत् चलच्चित्रद्वयं राष्ट्रीयपुरस्कारेण बहुमानितम्। युद्धबन्दिनां परिष्कारविषयकं दो आंखें 12 हाथ चलच्चित्रं तु बर्लिन चलच्चित्रमहोत्सवे स्वीयकीर्तिपताकाम् उत्तोल्य
गोल्डन ग्लोब अवार्ड इति बहुमानेनापि सभाजितम्। अच्छे आदमी बनने के लिए हम जा रहे हैं, हमें चोरी का नहीं खाना चाहिए। फेंक दो वो रोटी। फेंक दो। चलचित्र निर्माण विषयकः तदीय प्रविधिः तदीयो दृष्टिकोणश्च सद्यस्तन निर्देशकेषु क्वचिदेव परिलक्ष्यते। वी शान्तारामेण तावत् चलचित्राणां मनोरञ्जन महत्त्वम् अनुपेक्ष्य विविधाभिनव संकल्पनाः उपयुक्ताः। तस्माच्च तदीय चलचित्राणि न केवलं दर्शकानाम् अपितु समीक्षकाणामपि स्तुतिपात्रतां गतानि। हिंदी चलचित्रैः सममेव तेन मराठी चलचित्रक्षेत्रेऽपि प्रचुरख्यातिरुपार्जिता। वी शान्तारामस्य विविधचलचित्राणां नायिका तदीया च पत्नी अभिनेत्री सन्ध्या इत्यनया सह तदीयं सामञ्जस्यम् अभूतपूर्वम् आसीत्। अन्ना साहेब इति नाम्ना लोकविश्रुतः वी शान्तारामः गतशताब्दीये 85तमे वर्षे भारतीयचलचित्रोद्योगस्य सर्वोच्चसम्मानेन दादासाहेब फाल्के पुरस्कारेण गौरवान्वितः आसीत्। चलचित्रजगते अपरिमितयोगदाता वी शान्तारामः गतशताब्दीये 90तमे वर्षे मुम्बय्यां पञ्चत्वे निलीनः। वित्तोपार्जनमूलकानां साधारण मनोरञ्जकानाम् अद्यतनीन चलचित्राणां तुलनायां वी शान्तारामस्य चलचित्राणि तु सर्वथा भिन्नानि, जीवनमूलपरकानि, संवेदनशीलानि च परिलक्ष्यन्ते स्म। वार्तावली पक्षतः अस्मै महापुरुषाय विनम्रोऽयं श्रद्धाञ्जलिः। आगामिनि अंके पुनरन्यः कश्चित् प्रथितयशः स्मृतिपदम् आपादयिष्यति। पश्येयुः तावत् वार्तावलिः। धन्यवादः। चलचित्रमाध्यमेन लोकप्रबोधनं वी शान्तारामस्य आसीत् वैशिष्ट्यम्। प्रस्तुतिमेनाम् अधिकृत्यापि भवतां प्रतिक्रियाः ज्ञातुम् उत्सुकाः वयम्। भवतां पत्रोल्लेखक्रमे तावत् अस्मिन्नपि सप्ताहे अस्माभिः दर्शकाणां विविधप्रतिस्पन्दनानि अधिगतानि। अहमदाबादतः राजेश पटेलः ब्रूते यत् वार्तावल्याः दर्शनेन अहं संस्कृतस्य अभ्यासं करोमि। वार्तावलीदलाय मम शुभकामनाः। सञ्जीवकुमारः ब्रवीति यत् विश्वस्य सर्वाधिकवैज्ञानिकभाषायाः व्यावहारिकभाष्यमाणरूपस्य विश्वपटले पुनरुत्थापनाय वार्तावलीदलाय धन्यवादः। सहैवानेन कार्यक्रमस्य वाट्सएप सम्पर्कम् उपपादयितुमपि निवेदनं कृतम्। फेसबुक, ट्विटर चेति माध्यमद्वयमपि सोत्साहं भवद्भिरुपयुज्यते इति तु नूनं हर्षप्रकर्षविषयः। यूट्यूब सञ्जालेऽपि वार्तावल्याः विविधाङ्काः अवलोकयितुम् उपलब्धाः सन्ति, तत्रापि अवलोकनीयम्। इदानीं प्रस्तौमि किञ्चित् आह्लादकरम्। आलोक शर्मा नामधेयेन दर्शकेन पश्चिमबङ्गाले सिलिगुडितः संस्कृतगौरवगायिनी काव्यकृतिरेका प्रेषिता। शृण्मस्तावत्। जिस भाषा में देवों ने संवाद किया था धरती पर, जिस भाषा में गीता का यशगान मिला था धरती पर, वह अमृत देवमयी भाषा जन जन की भाषा संस्कृत है। वह देवनागरी लिपिबद्ध देवों की भाषा संस्कृत है। वेदों की अमर निधि हमको संस्कृत भाषा में मिलती है। इस माँ की कोख में ही सारी दुनिया की भाषा पलती हैं। आओ मिलकर के हम सारे सेवा इसकी निस्वार्थ करें, इसका यशगान करें दिल से, पीढ़ी के हित परमार्थ करें। कवितानन्दस्य अनुभूतिपुरस्सरमेव विरम्यते अस्माभिः। सकलसप्ताहस्य इतिवृत्तमादाय पुनरागमिष्यामः भवताम् आमोदनाय। भवेत् तावत् शुभं मङ्गलम्।